ಇಂದು ಶಿವ ಪ್ರದೋಷ ಮಾಘ ಮಾಸದಲ್ಲಿ ಪ್ರದೋಷ ಪ್ರದೋಷ ಸಮಯ ನಾವು ಶಿವನನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂಜಿಸಬೇಕು ಶಿವನ ದೇವಾಲಯಕ್ಕೆ ಹೋಗಬೇಕು ಶಿವನಿಗೆ ಅರ್ಚನೆ ಆಗಲಿ ಅಭಿಷೇಕ ಆಗಲಿ ಶಿವನ ಸ್ತುತಿಗಳನ್ನು ಶಿವನಿಗೆ ಭಕ್ತಿ ಗೀತೆಗಳನ್ನು ಹಾಡೋದು ಏನಾದರೂ ಮಾಡಿ ನಾವು ಶಿವನ ಭಕ್ತಿಯಿಂದ ಪೂಜಿಸಬೇಕು ಇದು ಶಿವನಿಗೆ ಸ್ತೋತ್ರ ಚಂದ್ರಮೌಳೀಶ ಸ್ತೋತ್ರ ಜಪರತಾನಾಂ ओङ्काराथं मुदा विभृण्वानम् ओजप्रदं न तेभ्यः तमहं प्रणमामि चन्द्रमौळीशम् नम्रसुरासुरनिकरं नळिनाहङ्कारहारिपदयुगलम् नमदिष्टदानधीरं सततम् प्रणमामि चन्द्रमौळीशम् मननाद्यात्पदयोः खलु महतीं सिद्धिं जवात्प्रपद्यन्ते मन्देतरलक्ष्मीप्रदम् अनिशम् प्रणमामि चन्द्रमौळीशम् शितिकण्ठमिन्दुदिनकर शुचिलोचनमम्बुजाक्षविधिसेव्यम् नतमतिदानधुरीणम् सततम् प्रणमामि चन्द्रमौळीशम् वाचो विनिर्वर्तन्ते यस्मादप्राप्य हृदैवेति गीयन्ते श्रुतिततिभिः तमहं प्रणमामि चन्द्रमौळीशम् यच्छन्ति यत्पदाम्बुजभक्ताः कुतुकात् स्वभक्तेभ्यः सर्वानपि पुरुषार्थाः तमहं प्रणमामिचन्द्रमौळीशम् पञ्चाक्षरमनुर्वर्णैः आदौ स्तुतिं पठन्ेनाम् प्राप्य दृढां शिवभक्तिम् भुक्त्वा भोगाल्लभेत मुक्तिमपि